ओ श्री मैं क्लीं ग्लौ गंग गणपत नम वर वरदसर्वजनमेव नवाह गो मई क्रीं श्री श्रीमात्रे नम शिवशक्ण नमस्ो ओं श्रीगुरभ्यो नमजल्लवेणुगोपालेय स्वामीन ओं राम ओम झां मई ओं राम ओम त्रम ग ॐ नम श्रिवाय वेणुदत्तात्रेय नमः ॐ ऐं द्रौभ्रूं श्रीं वेणुदत्तलक्ष्मीदेव्यै नमः ॐ ह्रीं रां ह्रीं रां विष्णुशक्तये नम नमः ॐ श्रीमात्रेयै नमः ॐ देव्यै नमः श्रीबालादेवजै नमः श्रीबालामन्त्रगद्भाषकम् रूपिणीं सत्यामालिनी ऐं बीजरूपिणीं देवी बालादेवीं न मा जघम् वाग्भवां वारुणी पीतां वाचा सिद्धिप्रदां शिवां बलिप्रियं वरालाढ्या

मंत्रिणी युधिष्ठिरा महाबला नमा पर नमस्ते महाबाला नमस्ते शंकर प्रिया नमस्ते गुणातीता नमस्ते नमो नमः महामनीं मन्त्ररूपां मोक्षदामुक्तकेशिनीं मांसां श्रीचन्द्रमौलिं च स्मरामि सततं शिवां स्वयं भुवां स्वधर्मस्थां स्वात्मबोधप्रकाशिकां स्वर्णाभरणदीप्ताङ्गम् भजे आशब्दनिरतां हा हास्यां भाष्यप्रिया आश्या विभुं हुङ्कारौ दैत्यखण्डाख्यां श्रीबालां प्रणवां यघम् इत्यष्टकं महापुण्यं बालाय सिद्धिदायकम् ये पठन्ति सदा भक्त्या गच्छन्ति परमा गतिम् इति कुलचूडामणितन्त्रे श्रीबालमन्त्रगर्भास्तकं सम्पूर्णम् ॐ बालादेव्यै नमः ॐ बालादेव्यै नमः श्री बाला मूजंग स्तोत्रम् श्री नील लोहितं वाज जगद्योनि रूपं सुवेशिं च रक्तां मूलातीत सञ्ञाम महाभुष्यमुख्याम महासर्पभूषं भवेषादि पूज्यम्

अहा महालापशब्दां तथैथै तथैथै महानृत्य नृत्यां महात्युग्रपालाम्बजे गंहि नित्यां ननारिमहाजीशम्भो उहुः उः उहु पशो रक्तपाना धीमी धीम धीमी धीम मृदंग से शब्द महात्युग्रबालाजेहम हि नि महाचक्र संस्था त्रिमात्र स्वूप श्रीवादांग भूता महापुष्पमाला महादुख महाप्रेत संस्था महात्युग्रबालाजेहम हि नि रत्पद्मवक्त्रां भीमां सुकलापां महाकोमलाङ्गीं सुरेशेन मान्यां जगत्पालनैकाग्रचित्तां सुपुष्टां महाचुग्रबालं भजे गङ्गी नित्यां महादैत्यनाशिं नित्या महा कवीनां मुकस्थाम्

लभते नात्र संशय विवादे कलहे घोरे महादुखे पराजये ग्रहदोषे महारोजे पटे स्त्रोत्र विचक्षण सर्वोष विनश्यंते लभते वंचित पलमूतिगे पटे दिवशत्रुक्ष भवेत् महाचक्रे पटे देवी लभते परमं पदम् पूजन्ते पटते भक्त्या महाबलिफलप्रदं पितृगेहे तुर्यपदे पुण्यागारे शिवालये बिल्वमूले चैकवृक्षे रतो मधुसमागमे पटे स्तोत्रं महेशानि जीवन्मुक्तः समुच्यते त्रिकालं पठते नित्यं देवी

శత్రు భయం కలుగుతుంది శత్రు జయం కలుగుతుంది సర్వకార్య సిద్ధి కలుగుతుంది కాబట్టి ఈ ఉదయం మధ్యాహ్నం సాయంత్రం ఈ బాలా మంత్రాన్ని వింటూ ఉంటే అంతకన్నా మించింది అనుకోలేదు మహా గొప్ప మంత్రం శుభం భూయ